ओम श्री गुरुभ्यो नमः। हरिः ओम। प्रचरन्ति सर्गावन्तः प्रचरन्ति सर्गावन्तो निषङ्गिनो निषङ्गिनः सर्गावन्तः प्रचरन्ति सर्गावन्तो निषङ्गिनः प्रचरन्तीति प्रचरन्ति सर्गावन्तो निषङ्गिनो निषङ्गिनः सर्गावन्तो निषङ्गिनः सर्गावन्त इति सर्गावन्तः निषङ्गिन इति निषङ्गिनः ये एतावन्तो ये एतावन्तश्च चैतावन्तो ये एतावन्तश्च चैतावन्त एतावन्तश्च भूजागुंसो भूजागुंसश्चैतावन्त एतावन्तश्च भूजागुंसः च भूजागुंसो भूजागुंसश्च च भूजागुंसश्च च भूजागुंसश्च च भूजागुंसश्च भूजागुंसश्च च भूजागुंसो भूजागुंसश्च दिशो दिशश्च भूजागुंसो भूजागुंसश्च दिशः च दिशो दिशश्च च दिशो रुद्रा रुद्रादिशश्च च दिशो रुद्राः दिशो रुद्रा रुद्रादिशो दिशो रुद्रावितस्थिरे वितस्थिरे रुद्रादिशो दिशो रुद्रावितस्थिरे रुद्रावितस्थिरे वितस्थिरे रुद्रा रुद्रावितस्थिरे वितस्थिर इति वितस्थिरे तेषागं सहस्रयोजने तेषां सहस्रयोजने वाव सहस्रयोजने तेषां सहस्रयोजने सहस्रयोजने वाव सहस्रयोजने वधन्वा निधन्वान्यव सहस्रयोजने वधन्वानि सहस्रयोजन इति सहस्रयोजने अवधन्वा निधन्वान्यवा वधन्वानि तन्वसि धन्वान्यवा वधन्वानि तन्वसि धन्वानि तन्वसि धन्वानि तन्वसि तन्मसीति तन्मसि नमो रुद्रेभ्यो नमो रुद्रेभ्यो ये रुद्रेभ्यो नमो रुद्रेभ्यो ये रुद्रेभ्यो ये रुद्रेभ्यो ये पृथिव्यां ये रुद्रेभ्यो ये पृथिव्यां ये पृथिव्यां ये पृथिव्यां ये पृथिव्यां ये पृथिव्यां ये पृथिव्यां ये अन्तरिक्षे ये पृथिव्यां ये अन्तरिक्षे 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 ये दिवि दिवि ये अन्तरिक्षे ये दिवि ये दिवि ये येषां दिवि ये दिवि येषां दिवि येषां दिवि येषामन्नमन्नै येषां दिवि येषामन्नं येषामन्नमन्नै येषामन्नं वातोन्नै येषामन्नं वातः अन्नं वातोन्नमन्नं वातो वर्षं वातोन्नमन्नं वातो वर्षं वातो वर्षमिषवो वर्षं वातो वर्षमिषवः वर्षमिषव इषवो वर्षमिषवस्तेभ्य इषवो वर्षमिषवस्तेभ्यः इषवस्तेभ्यो दशतेभ्य इषवस्तेभ्यो दशतेभ्यस्तेभ्यो दश प्राचीर्दशतेभ्यस्तेभ्यो दश प्राचीः दश प्राचीर्दश प्राचीर्दश दक्षिणा दश प्राचीर्दश दक्षिणा दश दक्षिणा दश दक्षिणा दश प्रतीचीर्दश दक्षिणा दश प्रतीचीः दश प्रतीचीर्दश प्रतीचीर्दश दश प्रतीचीर्दश प्रतीचीर्दशोदीचीरुदीचीर्दश प्रतीचीर्दशोदीचीः दशोदीचीरुदीचीर्दश दशोदीचीर्दश उदीचीर्दशोदीचीरुदीचीर्दशोर्ध्वा ऊर्ध्वा दशोदीचीरुदीचीर्दशोर्ध्वाः दशोर्ध्वा ऊर्ध्वा दशोर्ध्वास्तेभ्यस्तेभ्य ऊर्ध्वा दशोर्ध्वास्तेभ्यः ऊर्ध्वास्तेभ्यस्तेभ्य ऊर्ध्वास्तेभ्यो नमो नमस्तेभ्य ऊर्ध्वास्तेभ्यो नमः तेभ्यो नमो नमस्तेभ्यस्तेभ्यो नमस्ते ते नमस्तेभ्यस्तेभ्यो नमस्ते ते नमो नमस्ते नो नस्ते नमो नमस्ते नः तेनो नस्ते तेनो मृडयन्तु नस्ते तेनो मृडयन्तु नो मृडयन्तु नो मृडयन्तु ते मृडयन्तु नो मृडयन्तु ते मृडयन्तु ते यञ्यन्ते मृडयन्तु ते यं ते यञ्यन्ते ते यन्विष्मोद्विष्मो यन्ते ते यन्विष्मः यन्विष्मोद्विष्मो यन्विष्मो योद्विष्मो यन्विष्मोजः विष्मो योद्विष्मोद्विष्मो यश्च च योद्विष्मोद्विष्मो यश्च जयो यश्च नोनश्च यो यश्च नः च नोनश्च च नोद्वेष्टि द्वेष्टिनश्च च नोद्वेष्टि
नोद्वेष्टिद्वेष्टिनो नोद्वेष्टितं तन्वेष्टिनो नोद्वेष्टितं द्वेष्टितं तन्वेष्टिद्वेष्टितं वो वस्तन्वेष्टिद्वेष्टितं वः तं वो वस्तन्तं भोजम्भे जम्भे वस्तन्तं भोजम्भे भोजम्भे जम्भे वो भोजम्भे दधामि दधामि जम्भे वो भोजम्भे दधामि जम्भे दधामि दधामि जम्भे जम्भे दधामि दधामीति दधामि हरिः ओम्।